सर्वेभ्यो नमः। प्रियाः श्रोतारः, भवतां समेषाम् एतस्मिन् ज्ञानवर्धके भिन्न भिन्न प्रभागैः सुसज्जिते संस्कृत साप्ताहिकी कार्यक्रमे हार्दिकं स्वागतम् अभिनन्दनं च। मनोविनोदकरं नूतनमङ्कम् आदाय उपस्थितास्मि अहं ऋचा झा। श्रोतारः आगच्छन्तु अविलम्बेन कार्यक्रमस्य प्रारम्भं कुर्मः सुभाषितेन, यत् प्रस्तौति अस्माकं सहयोगिनी साधना शर्मा। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। अर्थात हे भारत, सभी मनुष्यों की श्रद्धा उनके अंतःकरण के अनुरूप होती है। यह मनुष्य श्रद्धामय है, इसलिए जो जैसी श्रद्धा वाला है वही उसका स्वरूप है। समीचीनम्। भोः रसिकाः श्रोतृवृन्दाः, अधुना क्रमो वर्तते प्रसङ्गप्रभागस्य, यत्र नीतिसम्बद्धश्लोकम् आधृत्य उपस्थिता अस्ति अस्माकं सहयोगिनी सुषमा कुमारी। साहित्य संगीत कला विहीनः साक्षात् पशुः पुच्छ विषाणहीनः। तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्। तद्भागधेयं परमं पशूनाम्। सुन्दरम्। श्रोतारः, समाजे प्रचलितस्य घटनाक्रमस्य ज्ञानाय वर्तते अस्माकं प्रभागोऽयम्। आगच्छन्तु साप्ताहिकी वार्ता प्रभागे जानीमः जतिनशर्मणा जगति प्रचलिताः वार्ताः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः बोत्सवाना नगरे भारतीय समुदायस्य सदस्यान् सम्बोधितवती। राष्ट्रपतिना दिल्ल्यां सञ्जाते आक्रमणे मृतकानां परिवाराय स्वीय संवेदना प्रकटीकृता। दिल्लीकार विस्फोटस्य उत्तरदायिनः न्यायालयस्य समक्षं स्थापयिष्यन्ते, तेषां कृते दण्डः निश्चप्रचं भविष्यतीति रक्षामन्त्री राजनाथ सिंहः देशाय प्रतिज्ञापितवान्। दिल्ली रक्षण संवादं सम्बोधयन् श्री सिंहः सूचितवान् यत् प्रमुखानि अन्वेषण संस्थानानि घटनायाः विषये द्रुतं सम्यक् च अन्वेषणं कुर्वन्ति इति। 44तमः भारतान्ताराष्ट्रिय व्यापारोत्सवः नवदिल्ल्यां 14 दिनाङ्कात् भारतमण्डपे समारब्धः। वाणिज्योद्योग राज्यमन्त्री जितिन प्रसादः मेलायाः उद्घाटनम् अकरोत्। प्रधानमन्त्री नरेन्द्र मोदी पूर्व प्रधानमन्त्रिणः पण्डित जवाहरलाल नेहरू वर्यस्य जयन्त्यवसरे तस्मै श्रद्धाञ्जलिं समर्पितवान्। समग्र देशेन राष्ट्रगीतस्य वन्दे मातरम् इत्यस्य 50+100तमः वर्षोत्सवः गर्वेण आमानितः। साधुवादाः भवते। अयि श्रोतृजनाः, यथा जानीमो वयम् यत् अतिविशिष्टः वर्तते अस्माकं ज्ञानविज्ञानप्रभागः, यत्र प्रबुद्धाः अतिथयः आगत्य स्वानुभवेभ्यः विचारेभ्यश्च नवदृष्टिं प्रेरणाञ्च ददति। अद्य उपस्थितो अस्ति कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये व्याकरण साहित्य संकायाध्यक्षः प्रोफेसर दयानाथ झा वर्यः। चलन्तु शृण्मस्तावत् अद्यतनीयः विशेषः संवादः अस्माकं सहयोगिना पुनीत त्रिपाठिना सह। नमो नमः प्रियाः श्रोतृवर्याः। अद्य अस्माभिः सह संवादाय समुपस्थिताः सन्ति कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये व्याकरण साहित्य संकायाध्यक्षाः, स्नातकोत्तर व्याकरण विभागाध्यक्षाः, साहित्य विभागाध्यक्षाः च प्रोफेसर दयानाथ झा महोदयाः। नमो नमः। अहम् अस्मि प्रोफेसर दयानाथ झा, व्याकरण साहित्य संकायाध्यक्षः, विभागाध्यक्षश्च, कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयः। महोदयः, स्वागतं करोमि। अहं पुनीत त्रिपाठी भवताम् आकाशवाणी पक्षतः। महोदय, भवतां संस्कृते रुचिः कथम् अभवत्? कृपया प्रतिपादयन्तु। वयं संस्कृत सम्पोषका परम्परातः स्मः। पितामहद्वारा बाल्यकाले एव हितोपदेश
ज्योतिष सुबोध अमरकोश सप्तशती दुर्गा तर्क संग्रहादयो ग्रंथा मया अधीता। तदनन्तरं संस्कृतम् अधिकं ज्ञातुम् अग्रेसरोऽहं जातः। संस्कृत पठनेन न केवलं शिक्षण संस्थायाम् आदरः सञ्जातः अपितु कर्मकाण्डस्य करणे किञ्च ज्योतिषस्याध्ययनेन तत्प्रयोगेण च समाजे बहु आदरः सञ्जातः। अतएव दिनानुदिनं संस्कृतं प्रति रुचि संवर्धिता जाता। भवन्तः विश्वविद्यालये सार्ध-3 वर्षैः विभागाध्यक्षाः सन्ति। तत्र संस्कृतप्रचाराय भवद्भिः किं कृतं? विभागं कथम् उन्नयनं कृतवान्? कृपया एतदपि प्रतिपादयन्तु। अस्मिन् मध्ये पर्यावरण संरक्षणम् इति संगोष्ठी मया आयोजिता। हिंदी पखवाड़ा, स्वच्छता हेतु चित्रावली प्रतियोगिता, दीनबन्धु झा महोदयस्य व्यक्तित्वं कृतित्वं च, शास्त्री कक्षायाः कृते संस्कृतस्य अल्पावधि कार्यक्रमस्य निर्माणं, नवान्निक महाभाष्ये पारिभाषिक शब्दानां समीक्षणं, तत्र राष्ट्रीय संगोष्ठी, भारतीय दर्शन अनुसंधान परिषद, कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयो संयुक्त तत्वावधाने संजाता। तत्र संयोजकस्य दायित्वं मया सम्पादितम्। महोदयः, भवन्तः शोधप्रभारिणः आसन्। व्याकरणशास्त्रे शोधस्य का संभावना? कृपया उच्यताम्। व्याकरण शास्त्रे शोधस्य संभावना अष्टाध्याय्यां विद्यते, महाभाष्ये विद्यते, परिभाषेन्दुशेखरे, लघुशब्देन्दुशेखरे, काशिकावृत्त्यां, सिद्धान्तकौमुद्यां, वाक्यपदीयम् इत्यादि ये ग्रन्थाः सन्ति तत्र सर्वत्र शोधस्य संभावना विद्यते। तत्र समीक्षाकरणं, तत्र तुलनात्मकाध्ययनम् आवश्यकम् अस्ति। तत्र सामाजिक दृष्ट्या किं तत्र कृतमस्ति तत्र विचारणा विद्यते। अष्टाध्याय्यां कुत्र सामाजिक व्यवस्था विद्यते तेषाम् अवलोकनम्, तेषां समीक्षणं। महाभाष्ये कुत्र सामाजिक व्यवस्था विद्यते, परिभाषेन्दुशेखरे कुत्र सामाजिक व्यवस्था विद्यते, सर्वेषां समीक्षणम्। अन्येषु ग्रन्थेष्वपि समीक्षणम् आवश्यकम् अस्ति। अतः व्याकरणे महती संभावना शोधस्य विद्यते। महोदय, भवताम् अनेकाः रचनाः सन्ति। रचनाभिः परिचयं कारयन्तु अस्माकं श्रोतॄन्। मया बहुविधा रचना कृता। तत्र सर्वप्रथमा रचना विद्यते प्रश्नोत्तर संग्रह। अयं ग्रन्थः शास्त्री कक्षायाः कृते विद्यते। तत्र प्रश्नोत्तर रूपेण ग्रन्थगत ये प्रश्नाः सन्ति तेषां समाधानम् अपि विद्यते। अन्ये ये समसामयिकाः विषयाः सन्ति इतिहासम् अधिकृत्यापि ये प्रश्नाः सन्ति तेषां समेषां समाधानं तत्र विद्यते। ते शास्त्री कक्षायाः कृते परमोपयोगी ग्रन्थः। तदनन्तरं शक्तिवाद समीक्षणं विद्यते। तत्र शब्द शक्ति विचार विस्तार रूपेण विद्यते। मनोरमा पाठ्यलेखनं दिल्लीतः प्रकाशितः अस्ति। केन्द्रीय सर्वकारस्य यत् संस्थानं विद्यते तस्मात् प्रकाशितम् अस्ति। महाभाष्य मंथनी इत्यस्य ग्रन्थस्य सम्पादनं मया विहितम्। तत्र महाभाष्यस्य पस्पशान्निकम् अधिकृत्य प्रत्याहारान्निकम् अधिकृत्य व्याख्या विद्यते। तस्या व्याख्याया सम्पादनं मया विहितम्। सचित्र विद्वत् परिचयः अपि मया प्रकाशितः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य प्रकाशन विभागतः महाभाष्य मंथनी सचित्र विद्वत् परिचयः अनयोः ग्रन्थः प्रकाशितः सञ्जातः। तदनन्तरं संस्कृत व्याकरण चन्द्रिका इदं पुस्तकम् अपि मया प्रकाशितम्। तत्र व्याकरणस्य
सूक्ष्म रीत्या संक्षेप रीत्या तत्र वस्तूनां वर्णनं विद्यते। तस्य संस्कृत भाषायां हिंदी भाषायामपि तत्र रचना विहिता बहु उपयोगिता तस्य विद्यते इदानीं समाजे। निबन्धा अपि मया अनेके प्रकाशिता। तत्र प्रायः 30 निबन्धा प्रकाशिता सञ्जाता विभिन्न संस्थानतः इति अस्माकं कृतयः विद्यन्ते। भवतां कर्मकाण्ड धर्मशास्त्र पक्षोऽपि दृढः। कदाचित् पर्वद्वयोः दिनाङ्कयोः भवति, तस्य किं कारणं, कथं निर्णयः भवेत्? पर्व विषये यदा कदा दिनद्वयम् एकं पर्व भवति तत्र जनानां मध्ये भ्रान्तिः समुपस्थिता भवति इति तु सुतरां सिद्धः। यतोहि युधिष्ठिरेण यक्षं प्रति उक्तः विद्यते यत् श्रुतिर्विभिन्ना स्मृतयश्च भिन्ना नैको मुनिर्यस्य वचः प्रमाणं धर्मस्य तत्त्वं निहितं गुहायां महाजनो येन गतस्य पन्था। यतोहि तत्र श्रुतयः विभिन्नाः सन्ति, तेषां विषयाः अपि विभिन्नाः सन्ति, स्मृतयः अनेके सन्ति, तेषां विषयाः अपि अनेके विराजन्ते, पुराणानि अपि बहूनि सन्ति, तेषाम् अपि विषयाः अनेके सन्ति, अनेके ऋषयः मुनयः विराजन्ते, सर्वेषां मतानि सन्ति, सर्वेषां मतानां मध्ये एकरूपता नास्ति। अतः एव पर्वणि विरूपता दृश्यते। इदानीं तु लोकतन्त्रे यस्य मतस्य अधिकाः सम्पोषकाः भवन्ति तस्यानुकरणं भवति। पञ्चाङ्गे अनेकेषां मतानां जनमतं सम्पोषकं विद्यते, तस्य अनुकरणं तत्र अस्ति। किन्तु अन्ये यदि केचन स्वतन्त्ररूपेण पञ्चाङ्गस्य प्रकाशनं कुर्वन्ति ते अपरं मतम् उद्धृत्य अन्यस्मिन् दिने कुर्वन्ति। अतएव विभिन्नता सञ्जाता। श्रुतिद्वैधं तु यत्र विद्यते तत्र तु उभयोः करणम् आवश्यकं विद्यते। यतोहि मनुस्मृतौ कथितम् अस्ति श्रुतिद्वैधं तु यत्र स्यात् तत्र धर्मा बुभुः स्मृतौ। किन्तु श्रुते पृथक् ये शास्त्रकाराः सन्ति, ये मुनयः सन्ति, तेषां यानि मतानि सन्ति ते यस्य मतस्य सम्पोषणं कुर्वन्ति तेषां मतानि अधिकृत्य पञ्चाङ्गकाराः प्रायः पर्व विलिखन्ति। तदनुसारेण वयं कार्यं कुर्मः। अतएव भिन्नता सञ्जाता। भिन्नतायामपि न किञ्चित् कष्टं विद्यते, तन्मतम् अपि मुनिप्रतिपादितं विद्यते। अतः चिन्ता मास्तु। एतत् प्रयोगकरणाय आकाशवाणीं प्रति धन्यवादम् अहं वितनोमि, साधुवादं च प्रकटीकरोमि। मान्य महोदयः, भवतः साक्षात्काराय नैजः समयः प्रकल्पितः। एतदर्थं भवतां धन्यतावचांसि समर्पयामि। धन्यवादः। एवं आकाशवाण्याः कृतेपि अहं धन्यवादं वितनोमि यत् एतादृशः संस्कृत साप्ताहिकी कार्यक्रमः करोति। तेन जनानां मध्ये साधु सन्देशः गच्छति, विदुषां परिचयः अपि समायाति। अत्र प्रवाचक पदे पुनीत त्रिपाठी महाभागाः विराजन्ते। तान् प्रति अहं धन्यवादं वितनोमि। श्रोतृभ्यः कृतेपि धन्यवादं प्रसारयामि यत् एते मनोयोगेन श्रुतवन्तः। तत्र ये अन्येपि कर्मकराः सन्ति तेभ्यः धन्यवादाः। प्रियाः श्रोतारः, चलामस्तावत् अग्रिमे संस्कृत दिग्दर्शन प्रभागे यत्र साधना शर्मा श्रावयति विश्वे संस्कृतस्य विकासाय प्रचाराय च अनुष्ठितान् कार्यक्रमान् वार्तारूपेण। श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये संगीत विभागस्य शुभारम्भः विहितः। साहित्य अकादम्या सह उच्चशिक्षायां संस्कृत रचनात्मकता विषयकः संवादः आचरितः। महिला अध्ययन केन्द्रे च आवश्यक पोषण संतुलित आहार इति विषयकं व्याख्यानम् आयोजितम्। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये कामेश्वर सिंह महाराजस्य जयन्ती आचरिता। पर्यावरण मञ्चेन च पादपारोपणं कृतम्। केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे मध्य क्षेत्रीय युव महोत्सवः सम्पन्नः।
श्री रघुनाथ कीर्ति परिसरे देवी भूमि सौरभ अन्ताराष्ट्रिय शोध पत्रिकायै मौलिक शोधालेखाः आमन्त्रिताः। काशी हिन्दू विश्वविद्यालये धर्मशास्त्र विभागे राष्ट्रिय कार्यशाला प्रवर्तते। असम विश्वविद्यालये संस्कृत सामाजिक विज्ञान विभागाभ्यां पुनश्चर्या पाठ्यक्रमः आरभ्यते। ललित नारायण मिथिला विश्वविद्यालये संस्कृत अध्ययन केन्द्रे प्रमाणपत्र डिप्लोमा पाठ्यक्रमयोः नामाङ्कनम् उद्घोषितम्। यूनेस्को इत्यनेन श्रीमद्भगवद्गीता नाट्यशास्त्रं च सूची मध्ये समाविष्टम्। भारत श्रीलंका संस्कृत महोत्सवः कोलम्बो नगरे आचर्यते। अखिल भारतीय विद्वत् परिषदि बिहारस्य राज्यपालेन विदुषां सम्मानं विहितम्। संस्कृत भारत्या कोयम्बटूरे अखिल भारतीय संस्कृत सम्मेलनम् आयोजितम्। अयि संस्कृत समाराधिकाः श्रोतृजनाः अधुना कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे एकां कथाम् आदाय उपस्थिता अस्ति सुषमा कुमारी। आगच्छन्तु शृण्मः ज्ञानवर्धिनी कथा। बालाः अद्य वयं बालमनोवल्लर्याम् एकां कथां शृणुमः। कथायाः शीर्षकः आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः। एकस्मिन् विशाले ग्रामे कश्चन भिक्षुकः आसीत्। यद्यपि सः उन्नतः दृढकायः च युवकः आसीत् तथापि सः भिक्षाटनं करोति स्म। मार्गे यः कोऽपि मिलति तं सः कथयति, कृपया भिक्षां यच्छतु, दरिद्राय दानं करोतु, पुण्यं प्राप्नोतु। केचन जनाः तस्मै धनं यच्छन्ति, केचन च तर्जयन्ति। एकदा तेन मार्गेण कश्चित् धनिकः आगच्छति। सः भिक्षुकः मनसि एव चिन्तयति, अहो मम भाग्यम्, अद्य अहं प्रभूतं धनं प्राप्नोमि। भिक्षुकः धनिकं वदति, आर्य अहम् अतीव दरिद्रः अस्मि, कृपया दानं करोतु। धनिकः तं पृष्टवान्, तुम किमिच्छसि? आर्य अहं प्रभूतं धनम् इच्छामि इति सः सविनयम् उक्तवान्। तदा धनिकः वदति, अहं तुभ्यं 1000 रूप्यकाणि यच्छामि, त्वं मह्यं तव पादौ यच्छ। भिक्षुकः वदति, अहं मम पादौ तुभ्यं कथं ददामि? विना पादौ कथं वा चलामि? धनिकः वदति, अस्तु, त्वं 5000 रूप्यकाणि स्वीकुरु, मह्यं तव हस्तौ यच्छ। एवमेव भिक्षुकः शरीराङ्गानि क्रेतुमिष्टवान्, किन्तु भिक्षुकः निराकृतवान्। तदा धनिकः उक्तवान्, पश्य मित्र, तव समीपे एव 1000 मूल्यकानि वस्तूनि सन्ति, तथापि किमर्थं त्वम् आत्मानं दुर्बलं मन्यसे? सौभाग्येन तव वयं मानव जन्म प्राप्तवन्तः। अस्य सफलतार्थं प्रयत्नं कुरु, इतः गच्छ, शुभं भवतु। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः, नास्य उद्यमसमो बन्धुः कृत्वा यं न अवसीदति। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतमिति। यस्मिन् प्रभागे अस्माकं सहयोगिना ललितमोहन तिवारिणा प्रस्तूयते संस्कृत हिन्दी उडिया भाषासु नानाविध वाक्यानि। प्रथमं वाक्यमस्ति, बाल दिवसः प्रतिवर्षं नवंबर मासस्य 14 दिवसे आयोज्यते। बाल दिवस हर साल 14 नवंबर को मनाया जाता है। ओडिया भाषा में बाल दिवस प्रतिवर्ष नवंबर मासर 14 तारीखरे आयोजन होइथाय। द्वितीयं वाक्यमस्ति, अयं दिवसः पंडित जवाहरलाल नेहरू महाभागस्य जन्मदिन रूपेण मन्यते। यह दिन पंडित जवाहरलाल नेहरू के जन्मदिन के रूप में मनाया जाता है। ओडिया भाषा में यही दिन पंडित जवाहरलाल नेहरू का जन्मदिन भावे मना जाए। तृतीयं वाक्यमस्ति, अस्मिन् दिने विद्यालयेषु विशेष कार्यक्रमाः आयोजिताः भवन्ति। इस दिन स्कूलों में बच्चों के लिए विशेष कार्यक्रम आयोजित किए जाते हैं। ओडिया भाषा में यही दिन स्कूल मानंकरे विशेष कार्यक्रम आयोजन होइथाय। चतुर्थं वाक्यमस्ति, नेहरू महाभागं बालकाः स्नेहपूर्वकं चाचा नेहरू इति आकारयन्ति स्म। नेहरू जी को बच्चे प्यार से चाचा नेहरू कहते थे। ओडिया भाषा में नेहरू जी को पिलामाने स्नेहपूर्ण भावे चाचा नेहरू बोली कौथिले। पंचमं वाक्यमस्ति, अस्माभिः बालकानां शिक्षायाः स्वास्थ्यस्य च विषये चिन्तनं कर्तव्यम्। हमें बच्चों की शिक्षा और स्वास्थ्य पर ध्यान देना चाहिए। ओडिया भाषा में आमे पिलामानंक शिक्षाउ स्वास्थ्य विषयरे ध्यान देवा उचित। अहो सम्यक्। प्रियाः श्रोतारः, आगता अस्ति गमनवेला अधुना, किन्तु आगामि सप्ताहे पुनर्मिलिष्यामः नूतन विषयैः सह। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियाम् अस्मभ्यं प्रेषितुं शक्नुवन्ति। अस्माकम् ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। अस्तु तर्हि अनुज्ञापयन्तु अङ्क समापनाय।
नमो नमः।